गृहकार्यं तर्हि जानन्तु इति विभागे विद्यमानान् अभ्यासान् कुरुत। तत्र विभागत्रयम् अस्ति, तस्य सर्वाणि अपि सर्वेषां प्रश्नानाम् अपि उत्तराणि लिखित्वा आगच्छन्तु। अनन्तरं पूर्वं पठितानां धातूनां शब्दानां च कण्ठस्थीकरणं, कण्ठपाठार्थं विद्यमानानां श्लोकानाम् अभ्यासः, पुनश्च पठनाभ्यासं च कृत्वा आगच्छन्तु। तर्हि इदानीं प्रश्नानाम् अवकाशः। आदौ अत्र आगतान् प्रश्नान् पठामि। स्थात्वा तत्र उक्तम् अस्ति, अवनतः अपि उक्तम्, आपगा नदी इत्यस्यैव पर्यायपदम्। प्रायः दूरे इत्यस्य अनतिदूरे इति उक्तम् इति चिन्तयामि, परन्तु दूरे इत्यस्य समीपं निकटम् इत्येव साधु इति भासते। समय इत्यस्यापि समीपे इत्येव अर्थः। अस्य वाक्यं कथं वक्तव्यम् इति भगिन्यः कस्यश्चित् प्रश्नः। ही इस् गोयिङ्ग् वित् द टु बाय्स्। सः बालकाभ्यां सह गच्छति, बालकेन बालकाभ्यां इति बालकाभ्याम् इति द्विवचनम्, अतः सः बालकाभ्यां सह गच्छति। तत्र आदौ विद्यमान सः इत्यत्र सकारः विसर्गः, बालकाभ्याम् इति अत्र अस्ति, तत्र हकारः। अस्तु, इदानीम् अत्र हस्तं ये उत्तोलितवन्तः, एकवारं सर्वेषां हस्तम् अधः करोमि, प्रश्नाः सन्ति चेत् अधुना हस्तम् उत्तोलयन्तु। हस्तम् उत्तोलयन्तु। अस्तु, मुरली अय्यर् महोदय। Namaskara, Mahodaya. Namaste. Now that we have come to the near end of this course, what is the plan for final internal assessment or exams, if any, by SSS? Can you tell us something about this? Dopi patantaha smaha yada tasya assessment ityadi bhavati. तदानीं पुनः सूचयामः। तत्र कोर्स् एण्ड् असेस्मेण्ट् इति भवति एव, कदा इति सूचयिष्यामः। ओके, थैंक यू, धन्यवादः महोदय। तत्र स्पृहधातोः इच्छा, टु विश् अथवा टु डिज़ायर् इति अर्थः भवति।
अग्रे प्रवीण महोदय। ओके प्लीज प्लीज गो टू स्लाइड नंबर 26। हाँ महोदय। दिस क्वेश्चन नंबर 12 एंड 13 ग्रामस्य समीपे और ग्रामम समया यह दिस ग्रामम इज ऋषि ऋषिशृंगपुरम ग्रामम सो ऋषिशृंगपुरस्य समीपे सिरिमने जलपात अस्ति वा ऋषिशृंगपुरम समया नंदिनी नदी वहति इति सम्यक अस्ति वा। आम ग्राम समीपे इति स्वीकृतं चेत् ग्रामस्य समीपे इत्येव भवतु। यदि समय इति स्वीक्रियते तर्हि ग्रामं समय। बट इंस्टेड ऑफ ग्रामम एंड ग्रामस्य इफ यू पुट द नेम ऑफ द विलेज ऋषिशृंगपुरस्य समीपे। आम सत्यम। ओके एंड देन वन मोर डाउट इन दिस इत्यादिनी इत्यादिनी संधि इति इति अधिक आदिनी आदिनी एवं रूपः कथं भवति। आदिनी आदि दीर्घ अस्ति न आदिनी। आम तत्र दीर्घः एव भवति। अदस अदस इज द न न अदस अदस अत्र न भवति। आदि आदिनी इति रूपः कः भवति। पुल्लिंगे इत्यादयः इति भवति। स्त्रीलिंगे इत्याद्याः इति भवति। नपुंसकलिंगे इत्यादीनि इति एवं रूपं भवति। ओके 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 धन्यवादः। अस्तु धन्यवादः महोदय। प्रकाश मोहिनी भगिनी दिस सह सेंटेंस तेषां बालकः सेवकेन सह विद्यालयं गच्छन्ति। दोस चिल्ड्रन गो टू स्कूल विद सर्वेंट इज इट ओके। आम सह बालकाभ्यां सह विद्यालयं गच्छति इति खलु। नो सह सह तेषां बालकः सेवकेन सह विद्यालयं गच्छन्ति। तेषां बालकः वा। अस्तु दोस चिल्ड्रन गो टू स्कूल विद सर्वेंट विद द सर्वेंट सेवकेन। ते बालकाः ओके सेवकेन सह विद्यालयं गच्छन्ति। ओके ते बालकाः ओके आम धन्यवादः। धन्यवादः। अग्रे अमिता भगिनी नमस्ते भगिनी। नमस्ते। सूर्यास्तस्य इज सूर्य प्लस सूर्यास्त एंड यह एंड इज इट विसर्ग संधि आल्सो। न न न सूर्यास्त इति एकं पदं स्वीकुर्मः चेत् सूर्य प्लस अस्त इति सवर्ण दीर्घ संधिः भवति। इदानीम् अत्र अस्माकं सूर्यास्तस्य इति अस्ति। सूर्यास्तस्य इति षष्ठी विभक्तिः यथा रामस्य कृष्णस्य रमेशस्य इति षष्ठी विभक्तिरूपं तथा अत्रापि सूर्यास्तस्य इति षष्ठी विभक्तिः अस्ति। अतः विभागः सूर्य प्लस अस्तस्य इति करणीयम्। There's another doubt. Here, when you said अव्ययानां योगे द्वितीय तृतीय च विभक्ति भवति। हां भवति बिकॉज ऑफ द विभक्ति विभक्ति वन विभक्ति बिकॉज अव्ययां दैट वेरी मेनी एंड योगे द्वितीय विभक्ति विभक्ति इति एकवचनम् अतः भवति इति एकवचनम्। आम भवन्ति इज भवति
भवति. धन्यवादः भगिनी. संध्या भगिनी. भगिनी उन्नतः अस्ति खलु, तत्र वामदः कुब्ज अपि लिखितुं शक्नुमः वा? शक्यते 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 वा? अस्तु, धन्यवादः भगिनी. चन्द्ररेखा भगिनी. न श्रूयते. हरि ओम्. भगिनी सम्यक् न श्रूयते. त्वा प्रत्ययः अथवा त्वान्ताव्ययम् एवम् उभयतापि वक्तुं शक्यते. स्वान्तप्रत्ययः इति मास्तु, त्वा प्रत्ययः इति शक्यते. त्वा प्रत्ययस्य एव वयं त्वान्तम् इति वदामः. ल्यबन्तरूपम् अथवा ल्यबन्ताव्ययम्. सम्यक् नावगतं भगिनी प्रश्नः. आमां, तथा लेखितुं शक्यते. लेप् प्रत्ययः, त्वा प्रत्ययः, तुमुन् प्रत्ययः इति. अस्तु, धन्यवादः. अन्येषां केषामपि प्रश्नः अस्ति वा? मुरली महोदय, प्रश्नः अस्ति वा? प्रायः नास्ति इति चिन्तयामि. तर्हि इतोपि समयः अस्ति. अहं किं चिन्तयामि, शब्दान् पृच्छामि वा? वक्तुं शक्नुवन्ति?